सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरव सर्वकर्मसु। सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु। पूर्व्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुपातु दक्षिणे चण्डभैरव नैवेत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वर पूर्वभवं पातु विधाता च पाताले नन्दको विभुः सदो जातस्तु मां पायात् सर्वतो देवसेवितः देवो ननाते च वने घोरस्तथा वधूः जले तत्पुरुषः पातु स्थले ईशान एव च नागिनि पुत्रकः पातु पुत्रान्ने सर्वतः प्रभुः आकिनि पुत्रकः पातु दारास्तु राकिनी सुता पातु शाकिनिका पुत्रः संयं वै कालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजास्तथा महाकालोऽवतु क्षेत्रं श्रियमे सर्वतो गिरा व्याघ्रं व्याघ्रप्रियः पातु भैरवो नित्यसम्पदा इति भैरवकवच सम्पूर्णम्।